वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। श्री गणपती अथर्व शिष्य शांती मंत्र। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पक्षमाक्षवीर्यजत्राः स्थिरे अंगे दृष्टभासः तनूभिः व्यशमदेवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्ति शान्ति शान्तिः। हरि ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतं वचमि सत्यं वचमि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवाणुचा नवमशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाग्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वष्टति सर्वं जगदिदं त्वयैलमेष्टति सर्वं जगदिदं त्वयैलप्रत्येति। त्वं भूमिरापो नलो निलोभः त्वं चत्वारि वाक्पणादि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। स्वं ब्रह्मा त्वं विष्णु स्वं रुद्र स्वं इंद्र स्वं अग्नि स्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा स्वं ब्रह्म भूर्यस्वरोम। गणादिं पूर्व उच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन तुलसीतं त्वतारिणं रुद्धम् एतत्त्वमनुष्यस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अणुस्वार शान्त्यरूपं बिन्दुरुत्तरूपं नादः सन्धानां सहिता सन्धिः सैषा गणेशविद्या। गणकऋषिः नृष्यत गायत्री छन्दः गणपतिर्देवता। ॐ गणगणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एतदन्तं चतुर्हस्तं पाशङ्कुशधारिणं रदं च वरदं हस्तेरबिभ्राणं मूषकध्वजं रक्तं रम्बोदरं
शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। फलश्रुति एथ अथर्वशिष्ययोदीते स ब्रह्म भूया कल्पते स सर्वसुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायं धियाणो दिवस्कृतं पापं नाशयति प्रातर्धियाणो रात्रिकृतं पापं नाशयति सायं प्रातः प्रमुञ्जाणो अपापो भवति सर्वत्राधियाणो अपविघ्नो भवति धर्मार्थकाममोक्षच्च विन्दति इदमथर्वशिष्यमशिष्यायण देयम् यो यादिमोहोद्यास्तिति स पापीयाण भवति सहस्रावर्तनान् यं यं कामामधीते तं तमनेन साधयते अनेन गणपति अभिश्चिन्ति स वाग्मी भवति चतुर्थ्यामणश्रम जपति स विद्यवान् भवति इथ अथर्ववाक्यां ब्रह्माद्याचरणं विद्यात् न बभेति कदाचनेति यो दुर्वाङ्कुरयजति स वैष्णोपमो भवति यो लार्जेर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमीर्भिर्यजति स सर्वलभते अष्टो ब्राह्मणां सम्यग्रायित्वा सूर्यवर्चस्व भवति सूर्यग्रहे महानद्यां प्रतिमासनितो वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति यः एवं वेद इत्युपनिषत्। ॐ शान्ति शान्ति शान्तिः।